इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका साधना शर्मा प्रथमं मुख्यः वार्ताः देशे कोविड रोगात् स्वस्थीभूतामिति 88% अधिका अभूत् तेलंगाना कर्नाटक महाराष्ट्र प्रदेशेषु अतिवृष्ट्या प्रभावितेषु क्षेत्रेषु सुरक्षोद्धार कार्यं प्रचलति। भारतीय नौ सैनिकैः सुपरसोनिक क्रूज मिसाइल ब्रह्मोस प्रक्षेपास्त्रम् अद्य अरब अर्णवे सफलतया परीक्षितम्। भाजपा दलस्य नेता अपि च गृहमंत्री अमित शाहः न्यगदत् यदि भाजपा दलेभ्यः बिहार विधानसभा निर्वाचने अधिकानि आसनानि प्राप्यन्ते तदा अपि नीतीश कुमारः एव आगामी मुख्यमंत्री भविता। अपि च दिल्ल्याः निकटवर्तिषु राज्येषु धान्य कलकानां ज्वलनात् राष्ट्रिय राजधान्याः वायु गुणवत्ता चिंताजन्या वर्तते। इदानीं वार्ताः विस्तरेण। देशे कोविड रोगात् स्वस्थीभूतामिति 88% अधिका अभूत्। भारते कोविड 19 महारोगात् स्वस्थीभूतामिति 88% अभूत्। इयम् एका महती उपलब्धिरस्ति। स्वास्थ्य मन्त्रालयेन उक्तं यत् देशे स्वस्थीभूताः रोगिणः 97,000+65,00,000 अधिकाः जाताः। इदानीं 83,000+7,00,000 रोगिणः उपचर्यन्ते। मृत्युमिति 1.52% अभूत्, यत् विश्वे न्यूनतमा विद्यते। स्वस्थीभूतानां संख्या सततं वर्धमाना वर्तते। अनेन रोगिणां संख्या न्यूनतरा भवति। इदानीं समये उपचार्यमाणानां रोगिणां कुलसंख्यायाः 10.45% समम् अस्ति। तेलंगाना कर्नाटक महाराष्ट्र प्रदेशेषु अतिवृष्ट्या प्रभावितेषु क्षेत्रेषु रक्षोद्धार कार्यं प्रचलति। तेलंगानायां कर्नाटके महाराष्ट्रे च अतिवृष्ट्या प्रभावितेषु क्षेत्रेषु रक्षोद्धार कार्यं प्रबलतया वर्तते। तेलंगानायां गत 24 होरायां कोरोनायाः 36,400+1,000 रोगिणः समायातः। अनेन सहैव राज्ये इदानीं यावत् 11,122,000+2,00,000 रोगिणः पुष्टिः अभूत्, यः तेलंगानायां 140,000+ प्रतिरूपाणि परीक्षितानि। राज्ये कोरोना रोगात् स्वस्थीभूतामिति 99.5% अभवत्। इदानीं यावत् राज्ये 90,77,98,000+1,00,000 रोगिणः कोरोनातः स्वस्थः जातः। उत्तर कर्नाटके गतदिवसैः अतिवृष्टेः कारणात् सामान्यं जनजीवनम् अस्तव्यस्तं च वर्तते। सम्पत्तीनां क्षतिरपि जाता। महाराष्ट्रे सांगली सितारा कोल्हापुर जनपदेषु अतिवृष्ट्या सस्यानां क्षतिः अपि अभवत्। भारतीय नौ सैन्य बलेन पराध्वनिक सुपरसोनिक क्रूज मिसाइल ब्रह्मोस इत्यस्य आधुनिक प्रक्षेपास्त्रस्य अद्य बंगाल खात्यां नौ सैन्य बलस्य INS चेन्नई इत्यस्मात् विध्वंसक युद्धपोतात् सफलं परीक्षणं सम्पादितम्। परीक्षणस्य अवधौ प्रक्षेप्यास्त्रेण अनेन अरब खात्यां निर्दिष्ट लक्ष्य दृष्ट्वे सत्येव मुखीकृतम्। प्रतिरक्षा मन्त्रिणा राजनाथ सिंहेन भारतीय रक्षानुसन्धान विकास संघटनाय ब्रह्मोस समवायाय भारतीय नौ सैन्यबलाय च शुभकामनाः वितरिताः। भारतीय रक्षानुसन्धान विकास संघटनस्य अध्यक्षः अब्रवीत् यत् अनेन हि भारतीय सैन्यबलम् इतोपि सुदृढी भविष्यति। इदं हि भारतस्य प्रमुख प्रहार प्रक्षेपास्त्रेषु वर्तते अन्यतमम्। अवधेयास्पदं वर्तते यत् तथ्यमिदं वर्तते
यत् ब्रह्मोस इत्याख्यस्य अस्य प्रक्षेप्यास्त्रस्य विकासः निर्माणं च भारत रूस देशभ्यां कृतम् अस्ति। भाजपा दलस्य नेता गृहमंत्री च अमित शाहः न्यगदत् यत् यदि भाजपा दलेभ्यः बिहार विधानसभा निर्वाचने अधिकानि आसनानि प्राप्यन्ते तदा अपि नीतीश कुमारः एव आगामी मुख्यमंत्री भविता। केन्द्रीय गृहमंत्री अमित शाहः आगामी बिहार विधानसभा निर्वाचनम् आलक्ष्य स्पष्टीकृतवान् यत् भारतीय जनता पार्टी इति दलं निर्वाचने जनता दल यूनाइटेड इत्यस्मात् दलात् अधिक आसनेषु विजयं प्राप्स्यति चेत् अपि नीतीश कुमारः एव राज्यस्य अग्रिमः मुख्यमंत्री भविष्यति इति। एकस्मिन् साक्षात्कारे असौ प्रावोचत् यत् नीतीश कुमारः पूर्वमेव अस्माभिः मुख्यमंत्री भविष्यति इति उद्घोषितम् आसीत्। बिहार विधानसभा निर्वाचने राष्ट्रिय जनतांत्रिक संयुतिः विजयम् अवाप्नुयात् इत्येतदर्थं वयं कटिबद्धाः स्मः। केन्द्रीय गृहमंत्री प्रावोचत् यत् बिहार राज्यस्य वासिनः सशक्त प्रशासनम् अवाप्स्यन्ति। केन्द्रीय मोदी प्रशासनम् राज्ये नीतीश प्रशासनम् इति द्विगुणित बलयुतं प्रशासनं भविष्यति इति। दिल्ल्याः निकटवर्तिषु राज्येषु धान्य कल्कानां ज्वलनात् राष्ट्रिय राजधान्याः वायु गुणवत्ता चिन्ताजन्या वर्तते। दिल्ल्याः प्रतिवेशी राज्येषु शस्यावशेषानां प्रज्वालनेन राष्ट्रिय राजधानी क्षेत्रीय वायोः गुणवत्ता वर्तते चिन्तावहा। अद्य प्रातः दिल्ल्याः वायु गुणवत्ता दूषिता मानांकिता। वायु गुणवत्ता मानांक सम्बद्ध विभागानुसारं वायोः गुणवत्ता 3/300 अंकिता। एतदनुसारं पंजाब हरियाणा दिल्ली इत्येतेषां समीपवर्तिषु क्षेत्रेषु शस्यानाम् अवशेषाः प्रज्वालितः येन हि स्थितिरियं चिन्ताकुला संजाता वर्तते। हैदराबादे अतिवृष्ट्या केषुचित् क्षेत्रेषु जलौघस्य स्थितिः गम्भीरायते। प्रधानमंत्री श्री नरेन्द्र मोदी न्यूजीलैंडस्य प्रधानमंत्री जैसिंडा अडेनायै निर्वाचनस्य विजयाय वर्धापनं प्रदत्तवान्। आईपीएल इति विंशति प्रतिविंशति क्रिकेट स्पर्धामालायां यः क्रीडिते द्वन्द्वे दिल्ली कैपिटल्स दलं चेन्नई सुपर किंग्स दलं पंच क्रीडकानां सुरक्षापूर्वकं पराजयत्। अद्य क्रीडाद्वयम् अस्ति। एकतः सनराइजर्स हैदराबाद दलं कोलकाता नाइट राइडर्स दलं अपरतः मुंबई इंडियंस दलं किंग्स इलेवन पंजाब दलं सम्मुखी करिष्यति। अन्ते पुनरेकवारं मुख्यः वार्ताः। देशे कोविड रोगात् स्वस्थीभूतामिति 88% अधिका अभूत्। तेलंगाना कर्नाटक महाराष्ट्र प्रदेशेषु अतिवृष्ट्या प्रभावितेषु क्षेत्रेषु सुरक्षोद्धार कार्यं प्रचलति। भारतीय नौ सैनिकैः सुपरसोनिक क्रूज मिसाइल ब्रह्मोस प्रक्षेपास्त्रम् अद्य अरब अर्णवे सफलतया परीक्षितम्। भाजपा दलस्य नेता अपि च गृहमंत्री अमित शाहः न्यगदत् यदि भाजपा दलेभ्यः बिहार विधानसभा निर्वाचने अधिकानि आसनानि प्राप्यन्ते तदा अपि नीतीश कुमारः एव आगामी मुख्यमंत्री भविता। अपि च दिल्ल्याः निकटवर्तिषु राज्येषु धान्य कल्कानां ज्वलनात् राष्ट्रिय राजधान्याः वायु गुणवत्ता चिन्ताजन्या वर्तते इति वार्ताः।